प्रधानमंत्री नरेंद्र मोदी अद्य पीएम स्वनिधि योजनायाः लाभार्थिनः सम्बोधयेत्। 1 लाख वीथिविक्रेतृभ्यः ऋणमपि वितरेत् प्रधानमंत्री। साम्प्रतं यावत् 62 लाखतः अपि अधिकेभ्यः वीथिविक्रेतृभ्यः भूयोपि 10 सहस्र कोटि राशिः प्रदत्तं गतः अस्ति इति अवधातव्यम्। प्रधानमंत्री नरेंद्र मोदी अद्य दिल्ली मेट्रो रेल यानस्य अंतर्गतं रेल पट्टिकाद्वयस्य आधारशिलां स्थापयेत्। लाजपत नगरतः साकेत जी ब्लॉक इति स्थलं यावत् अथ इन्द्रलोकतः इन्द्रप्रस्थस्थलं यावत् विस्तृतं स्यात् एतत् मेट्रो रेल पट्टिकाद्वयम्। उच्चस्तरीय प्रतिनिधिमण्डलेन सहकृतः भूटानदेशस्य प्रधानमंत्री शेरिंग टोब्गे इत्येषः अद्य भारतम् आयाति। 5 दिवसीये स्वीये यात्रावधौ भूटान प्रधानमंत्री राष्ट्रपतिपदासीनां द्रौपदी मुर्मुवर्याम् अथ प्रधानमन्त्रिणं नरेंद्र मोदिनं सम्मिलेत्। द्वयोः देशयोः सम्बन्धाः सुदृढा भवेयुः। निर्वाचनायुक्तानां नियुक्तिप्रक्रियाम् अन्तिमत्वेन सम्पादयितुम् अद्य भवेत् मन्त्रणा। प्रधानमन्त्रिणः नरेंद्र मोदिनः अध्यक्षतायुतं सदस्यीयं चयनसमितित्रयं नामभ्यः प्रदद्यात् परामर्शम्। अथ क्रीडावार्तासु ऑल इंग्लैंड ओपन बैडमिंटन चैंपियनशिप इत्येतस्यां प्रतियोगितायाम् अद्य महिलैकलद्वन्द्वे क्रीडेत् पीवी सिन्धुः। पुरुषैकलवर्गे तावत् लक्ष्यसेनाय अन्तिमषोडशस्थानावाप्तये स्पर्धा। पुरुषयुगलवर्गे तावत् चिराग सात्विकयोः युगलस्य इंडोनेशिया युगलेन सह भवेत् साम्मुख्यम्। अभिवादे अहमस्मै नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य सायं 5 वादने दिल्लीस्थिते जवाहरलाल नेहरू क्रीडाङ्गणे पीएम स्वनिधि योजना इत्येतस्याः लाभार्थिनः सम्बोधयेत्। अत्रावसरे पीएम स्वनिधि योजना इत्येतस्याः अन्तर्गतं प्रधानमंत्री दिल्लीवासिनः 5 सहस्र वीथिविक्रेतॄन् समेत्य 1 लाख वीथिविक्रेतृभ्यः ऋणमपि वितरेत्। ध्येयम् अस्ति एतत् यत् साम्प्रतं यावत् 62 लाखतः अपि अधिकेभ्यः वीथिविक्रेतृभ्यः भूयोपि 10 सहस्र कोटि राशिः प्रदत्तं गतः अस्ति। एतस्मिन् कार्यक्रमकाले प्रधानमंत्री दिल्ली मेट्रो रेलयानस्य 4th चरणस्य अन्तर्गतं रेलपट्टिकाद्वयस्य आधारशिलां स्थापयेत्। लाजपतनगरतः साकेत जी ब्लॉक इति स्थलं यावत् अथ इन्द्रलोकतः इन्द्रप्रस्थस्थलं यावत् विस्तृतम् एतत् मेट्रो रेलपट्टिकाद्वयम् आहत्य 20 किलोमीटर परिमितात् अपि अधिकं सुदीर्घं भविष्यति। येन दिल्ल्यां यातायातः सुगमः जनसम्पर्कः च इतोपि सरलायितः भवेत्। अथ एतेन दिल्लीमार्गेषु जनसम्मर्दनियन्त्रणे अपि सहायता आपादिता भवेत्। निर्वाचनायुक्तानां नियुक्तिप्रक्रियाम् अन्तिमत्वेन सम्पादयितुम् अद्य मन्त्रणा भवेत्। प्रधानमन्त्रिणः नरेंद्र मोदिनः अध्यक्षतायुतं सदस्यीयं चयनसमितित्रयं नामभ्यः परामर्शं प्रदद्यात्। ततः अनन्तरं चयनसमितेः परामर्शानुगुणं राष्ट्रपतिपदासीना द्रौपदी मुर्मुः निर्वाचनायोगे सदस्यद्वयस्य नियुक्तिम् अपि अद्य एव कुर्यात्। भारतीय जनता पार्टी इत्येतेन दलेन दिल्ल्याः मुख्यमन्त्रिणः नागरिकता संशोधनाधिनियम विषयकं वक्तव्यम् आश्रित्य प्रहृतमस्ति। भाजपा इत्येतस्य दलस्य वरिष्ठनेता रविशंकर प्रसादः उक्तवान् यत् नागरिकता संशोधनाधिनियम विषयकं केजरीवाल वक्तव्यं विचित्रां निरर्गलतां स्वस्मिन् धत्ते इति। वस्तुतः अधिनियमस्य एतस्य कारणात् आजीविकावसरहानिः न कथमपि उत्पन्ना स्यात् न च कस्यचित् नागरिकता एव हृता भवेत् इति तदीयं कथ्यम्। आज केजरीवाल का एक बहुत ही विचित्र वक्तव्य आया है। बाहर के लोग नौकरी लेंगे, न किसी की नौकरी ली जाएगी न किसी की नागरिकता ली जाएगी। ये बात हम बहुत स्पष्ट रूप से कहना चाहते हैं। रविशंकर प्रसादः विपक्षम् आलक्ष्य सघोषम् उक्तवान् यत् विपक्षेण नागरिकता संशोधनाधिनियम विषयकं मिथ्याभाषणं तावत् पूर्वं त्यक्तव्यम्। भाजपा इत्येतद्दलीयः नेता उक्तवान् यत् वयं दक्षिणपक्षकारान् उद्दिश्य अपि वक्तुमिच्छामः यत् ते मिथ्याभाषणं त्यजन्तु इति। गृह विभाग ने भी बाकायदे एक स्टेटमेंट इशू किया है कि सीएए देश के मुसलमानों के विरोध में कुछ नहीं कहता। तो ये फिर बिना मतलब का प्रोपेगेंडा क्यों किया जा रहा है? सीएए के नाम पर सांप्रदायिक उन्माद फैलाने वालों से मैं एक ही बात कहना चाहूंगा, कृपया करके झूठ का व्यापार करना बंद करें और इसके बारे में और
कृपया करके झूठ, गलतफहमी फैलाना समाप्त करें। रक्षा मंत्री राजनाथ सिंह राष्ट्रीय सैन्य प्रशिक्षु विस्ताराधृतस्य प्रस्तावस्य अनुमोदनं लक्षत्रयरीतीनाम् अनुषंगेण कृतवान्। विस्तारः एषः देशगत शैक्षिक संस्थासु एनसीसी इत्यस्य नाम राष्ट्रीय सैन्य प्रशिक्षु जनानां वर्धमानम् आह्वानं पूरयिष्यति इति अपेक्षते। 48-अधिक-19विंशतिशततमे वर्षे केवलं 20,000 एव राष्ट्रीय सैन्य प्रशिक्षकाः आसन्, ये अधुना सम्प्रवर्ध्य 20,00,000 भविष्यन्ति इति अनुमीयते। एवं जगति बृहत्तमं स्वपरिधानसंयुतं युवसङ्घटनमपि एतत् भविष्यति। उच्चस्तरीय प्रतिनिधिमण्डलेन सहकृतः भूटानदेशस्य प्रधानमन्त्री शेरिंग टोब्गे इत्येषः अद्य भारतं समायाति। 5 दिवसीये स्वीये यात्रावधौ भूटान प्रधानमन्त्री राष्ट्रपतिपदासीनां द्रौपदी मुर्मुवर्याम् अथ प्रधानमन्त्रिणं नरेन्द्र मोदिनं सम्मिल्य द्वयोः देशयोः सम्बन्धानां सुदृढीकरणार्थं विचारम् अद्य कुर्यात्। न्यूजीलैंड देशस्य उपप्रधानमन्त्री विन्स्टन् पीटर्स इत्यसौ भारतस्य प्रवासे आगतवान् आसीत्। ह्यः उपराष्ट्रपतिः जगदीप धनखड़ वर्यः न्यूजीलैंड देशस्य उपप्रधानमन्त्रिणं सम्मिलितवान्। गतवर्षस्य नवम्बर मासे न्यूजीलैंड देशे नूतन प्रशासनस्य सङ्घटनानन्तरम् उपप्रधानमन्त्रिणः विन्स्टन् पीटर्स इत्यस्य भारतस्य प्रथमा यात्रा एषा आसीत्। विन्स्टन् पीटर्स विदेशमन्त्रिणः डॉ एस जयशङ्करस्य आमन्त्रणेन ह्यः यावत् भारतस्य आधिकारिके प्रवासे आसीत्। अधिवक्ता प्रशांत भूषणः उच्चतमन्यायालये निर्वाचनायुक्तानां नियुक्तिसम्बद्धं विधानं प्रति साह्वानं याचिकायाः उल्लेखं कृत्वा अग्रिमश्रवणस्य आग्रहं कृतवान्। न्यायाधीशस्य संजीव खन्ना इत्येतस्य पीठिकायाम् उक्तं गतं यत् शुक्रवासरे सम्बद्धं वादश्रवणं भविष्यति इति। पश्चिम बंगाल राज्ये मार्च मासस्य 5मे दिनाङ्के पश्चिम कोलकाता क्षेत्रस्य बेहाला इत्याख्ये स्थले एकस्मिन् भोजनादिनृत्यपरे कार्यक्रमे महाविद्यालयस्य छात्रायाः एकस्याः मादकद्रव्याणां प्रयोगः ततः तस्याः सामूहिकबलात्कारः च इति विषयद्वयं प्रमुखभूतं जायमानमस्ति। एतस्मिन् प्रकरणे एकम् अल्पवयस्कं समेत्य 5 जनाः आरोपिताः सन्ति। मुख्याभियुक्तः कोलकाता निगमस्य 63 संख्याकस्य उपक्षेत्रस्य टीएमसी इत्येतस्य दलस्य पार्षदस्य पुत्रः अस्ति। पश्चिम बंगाल विधानसभायां विपक्षनेता सुवेन्दु अधिकारी इत्यस्य नेतृत्वे भाजपा इत्येतत् दलं बलात्काराभियुक्तानां विरुद्धं कठोरतया व्यवहरणाय बेहालास्थले विरोधप्रदर्शनं विहितवत्। महाराष्ट्रस्य मुख्यमन्त्रिणा एकनाथ शिन्दे इत्येतेन मुम्बईनगरस्य 8 संख्याकानां रेलस्थानकानां नाम परिवर्तनपरम् अनुमोदनं कृतम्। एतानि सर्वाणि रेलस्थानकानि आङ्ग्लैः दत्तैः नामभिः बहुवर्षेभ्यः प्रसिद्धानि आसन्। यथा तेषु मुम्बै सेण्ट्रल् इत्येतस्य स्थानकस्य नाम नाना जगन्नाथ शङ्कर सेठ स्थानकम् इति क्रियमाणमस्ति। वस्तुतः राज्यस्तरीये मन्त्रिमण्डले एतत्सम्बद्धम् अनुमोदनं प्राप्य शीघ्रमेव रेलस्थानकानां नाम परिवर्तनपरः प्रस्तावः एषः केन्द्रप्रशासनं प्रति प्रेषितः भवेत्। श्रीराम जन्मभूमि मंदिरं द्रष्टुम् अयोध्याधाम्नि बहुसंख्यायां श्रद्धालवः आगम्यमानाः सन्ति। राम जन्मभूमि तीर्थद्वारा एक्स इत्याख्ये सामाजिकान्तर्जालफलके एतत् तथ्यं प्रकाशितं यत् प्रतिदिनं रामजन्मभूमि मन्दिरे अनुमानतः सपादैकलक्षसंख्याकाः तीर्थयात्रिणः आगच्छन्तः सन्ति। तावत् साम्प्रतं भक्ताः प्रतिदिनं गृहे एव उपविश्य अयोध्याधामतः प्रत्यक्षतः आरार्तिकप्रसारणं द्रष्टुं शक्नुवन्ति। दूरदर्शने प्रतिदिनं प्रातः 6:15 अयोध्याधामस्थितात् श्रीराममन्दिरात् दैनिकम् आरार्तिकं परह्यः प्रभृति एव समारब्धम् अस्ति। केन्द्रीयः सूचना प्रसारण मंत्री अनुराग सिंह ठाकुरः अमेजॉन प्राइम इत्यत्र दूरदर्शनस्य स्वराज इति धारावाहिक कार्यक्रमम् आङ्किकीयरूपेण प्रदर्शितवान्। एतस्मिन् अवसरे अनुराग सिंह ठाकुरः उक्तवान् यत् स्वातन्त्र्यामृतमहोत्सवस्य प्रेरणाम् आदाय स्वराजाख्यस्य धारावाहिक कार्यक्रमस्य आरम्भः जातः, यत्र स्वातन्त्र्यसङ्घर्षे सदा लीनानां वीरयोद्धृजनानां ताः जीवनकथाः असाधारणत्यागकथाः विशेषरूपेण प्रस्तुताः, यासां विवरणलेशः अपि इतिहासपुस्तकेषु तथा माहात्म्येन उपन्यस्तं नास्ति इति। तावत् लौहपुरुषस्य सरदार वल्लभभाई पटेल वर्यस्य जीवनाधारितं सरदार द गेम चेंजर इत्याख्यं धारावाहिक कार्यक्रमम् अपि दूरदर्शनवाहिन्यां द्रष्टुं शक्नुवन्ति सर्वे। स्वराज कार्यक्रम भारत के स्वराज की खोज एक ऑडियो विजुअल इतिहास प्रस्तुत करता है। इस कार्यक्रम में स्वराज की अवधारणा को दर्शाने के लिए ऐतिहासिक घटनाओं का एक व्यापक संदर्भ में प्रस्तुत किया गया है।
इसमें राष्ट्रीय और अंतर्राष्ट्रीय दर्शकों को देश की भावना को सही दृष्टिकोण से समझने में मदद मिलेगी। हिंदी संस्करण का प्रसारण तो हमने कर दिया था, चाहे दूरदर्शन पर, ऑल इंडिया रेडियो पर पहले हो गया। अब इसको Amazon प्राइम पर आप देख पाएंगे और आज से ही 15 एपिसोड Amazon प्राइम वीडियोस पर उपलब्ध होगी। अत्र अवसरे प्रसारभारत्याः कार्यपालकाधिकारी गौरव द्विवेदी उक्तवान् यत् दूरदर्शनस्य प्रयासः एषः यत् एवं विधाः कार्यक्रमाः युववर्गं यावत् अधिकं गतं स्यात् इति। इन कथाओं को 75 एपिसोड्स में पिरो करके अगस्त 2022 से लेकर जनवरी 2024 के बीच में चलाया गया। प्रत्येक रविवार को ये कार्यक्रम प्रसारित होता था और 75 एपिसोड पूरे होने के बाद आज से ये कार्यक्रम अमेज़ॉन प्राइम वीडियो पर OTT के दर्शकों के लिए भी उपलब्ध होगा। इसके अतिरिक्त 1947 की अवधि में जो भारत की रियासतें थीं, उन रियासतों के भारत संघ में विलय का काम जो तत्कालीन गृह मंत्री लौह पुरुष सरदार पटेल द्वारा जो अंजाम दिया गया, उसकी कहानी हम लेकर के आए हैं सरदार द गेम चेंजर सीरियल के माध्यम से। रणजी ट्रॉफी इत्येतस्याः क्रिकेट क्रीडा प्रतियोगितायाः अन्तिमे निर्णायके च द्वन्द्वे मुम्बै वेदर्भयोः मध्ये क्रीडा जायमाना अस्ति। ह्यः क्रीडायाः चतुर्थः दिवसः आसीत्। तावत् मुम्बै दलम् अत्र स्वीयभद्रप्रदर्शनवशात् सुदृढस्थित्याम् आलक्ष्यते, यतः स्वकीयप्रथमपर्यायगतानाम् अधिकधावनाङ्कानां कारणात् विदर्भदलात् पूर्वमेव अग्रत्वं भजते मुम्बै दलम्। यद्यपि अद्य स्पष्टतः जयार्थं विदर्भदलीयाः अवशिष्टाः 5 स्तोभाः मुम्बै दलार्थम् अपेक्षिताः सन्ति इति अवधेयास्पदं तथ्यम्। ऑल इंग्लैंड ओपन बैडमिंटन चैंपियनशिप इति प्रतियोगितायाम् अद्य महिलैकलद्वन्द्वे PV सिन्धुः इत्येतस्याः सामुख्यं कोरियादेशस्य आन् सी यंग इत्यनया समं भवेत्। पुरुषैकलवर्गे तावत् अन्तिम षोडशस्थान समवाप्तये लक्ष्यसेनस्य स्पर्धा अपि अद्य डेन्मार्क दलस्य एंडर्स एंटोन्सेन इत्येतद्विरुद्धं भवेत्। पुरुषयुगलवर्गे तावत् चिराग सात्विकयोः युगलस्य इंडोनेशिया युगलेन सह भविष्यति सामुख्यम्। तत्रैव महिला युगलवर्गे भारतस्य तनीषा क्रास्टो अश्विनी पोनप्पा इत्येतयोः युगलम् अन्तिम षोडशचक्रे स्थानं प्राप्तुं चीनयुगलेन सह क्रीडिष्यति। तावत् एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।